ॐ आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदम्